व्याख्याने अतीव सौन्दर्यमस्ति, अत्यन्तम् आवश्यकतापि वर्तते। पापपरिहारार्थं कृतमेतद् व्याख्यानम्, अतः अस्य व्याख्यानस्य अवलोकनेन तेषां स्मरणेन तथा अन्यान्यव्याख्यानानुसारेण भागवतावलोकनेन पापपरिहारः जायते। भागवतस्य त्रीणि फलानि इति पद्मपुराणे श्रूयते। एकं फलं पापपरिहारः, तदर्थमेव महान् परीक्षिन् महाराजः भागवतश्रवणं पापपरिहारार्थं कृतवान्। यदा सः समीकर्षेः अंशे मृतसर्पं निक्षिप्य तत्र विद्यमानानां समग्रदेवतानाम् अवमानं चकार, तेन सञ्जातेन पापेन मुक्तिं प्रापयितुं, तस्मात् पापात् मुक्तिं प्राप्तुं भागवतम् अशृणोत् इति श्रूयते। एवञ्च भागवतश्रवणेन परीक्षिन्महाराजस्य पापनिवृत्तिः सञ्जाता। तदेव महाभागवतस्य एकं फलं, फलेषु अन्यतमम्। सवै महाभागवतः परीक्षित येनापवर्गाख्यमदभ्रबुद्धिः ज्ञानेन वैयासिकिशब्दितेन भेजे खगेन्द्रध्वजपादमूलम्। यस्मिन् नरके पतित्वा बहुकालं यातनाम् अनुभवन् पच्यमानः भवेत्, पच्यमानस्य तादृशः परीक्षन् महाराजः नरकमगत्वैव पापं सर्वं शोधयित्वा, भागवतेन शोधयित्वा भेजे खगेन्द्रध्वजपादमूलं, भगवतः पादमूलं भेजे इति श्रूयते। एवञ्च पापपरिहारः भागवतस्य एकं फलम्। अपरञ्च फलं प्रेतबाधानिवृत्तिः। कश्चन गोकर्णाख्यः भगवद्भक्तः यदा प्रेतबाधाम् अनुभवन्नासीत्, तदनन्तरं सः सूर्यस्य प्रार्थनया सूर्यं सम्प्रार्थ्य तेन ज्ञात्वा, तन्मुखात् ज्ञात्वा सप्ताहपर्यन्तं भागवतं वाचयामास, तेन तस्य प्रेतबाधा निवृत्तिः जाता। धन्या भागवती वार्ता प्रेतपीडा निवासिनी, प्रेतपीडा विनाशिनी इति वदन्ति। एवं भक्तिज्ञानविरागाणां प्रवृत्तिरपि जायते। भक्तिज्ञानविरागाणां स्थापनाय प्रकाशितम् इति भागवते एव उक्तम्। एवञ्च भक्तिज्ञानविरागाणां स्थापनाय भागवतं प्रकाशितं भगवता बादरायणेन। एवञ्च फलत्रयम्। अपरञ्च फलं विद्यते भयपरिहारः। सर्वत्रापि इदं भयं सर्वत्र व्यापकतया परिसृतमस्ति। तत्परिहारार्थं किं कर्तव्यम् इति विदेहराज प्रश्ने तदा वदन्ति कविः इति कश्चन ज्ञानी ऋषिः वदति, भयं द्वितीयाभिनिवेशतः स्यात् ईशादपेतस्य द्वितीयाभिनिवेशतः भयं भवति। वेदेपि वर्तते द्वितीयाद्वै भयं भवति इति, वेदे तु एवं श्रूयते द्वितीयाद्वै भयं भवति इति। तस्य व्याख्यानमेव भागवते क्रियते, द्वितीयात् भयं न द्वितीय अभिनिवेशतः भयं, भयं द्वितीयाभिनिवेशतः स्यात् इति एकादशस्कन्धे श्रूयते। अतः द्वितीयपदार्थेषु भगवतस्सकाशात् द्वितीयपदार्थेषु अत्यन्तम् अभिनिवेशः न करणीयः। केवलं भगवति एव अत्यन्ताभिनिवेशः भगवति करणीयः, अन्यत्र यथोचितं करणीयं, यथोचितं प्रदर्शनीयः स्नेहः, अतीव स्नेहः भगवत्येव प्रदर्शनीयः, तदा भयनिवारणं भवति। यन्माययातो बुधा भजेत्तं
भक्तैकयेशं गुरुदेवतात्मा एकया मुख्यया भक्त्या ईशं भजेत् तदा भयनिवृत्तिर्भवति इति भागवतस्य फलमुक्तम्। अस्य भागवतस्य महिमा व्याख्याने एवं श्रूयते, अर्थोऽयं ब्रह्मसूत्राणां भारतार्थ विनिर्णयः गायत्री भाष्यरूपोऽसौ वेदार्थ परिब्रह्मितः पुराणानां साररूपः साक्षात् भगवतोदितः द्वादशस्कन्धसंयुक्तः शतविच्छेदसंयुतः ग्रन्थः अष्टादशसहस्रः श्रीमद्भागवताभिधः इति। अयं भागवतग्रन्थः ब्रह्मसूत्राणाम् अर्थः कः? अर्थः ब्रह्मसूत्राणां गुणपूर्णत्वं, दोषदूरत्वं, ज्ञेयत्वं, गम्यत्वं च। भगवान् गुणपूर्णः इति प्रथमाध्यायार्थः, भगवान् दोषदूरः इति द्वितीयाध्यायार्थः। भगवानेव ज्ञेयः, स एव गम्यः, प्राप्यः इति उर्वरितस्य अध्यायद्वयस्य अर्थः। स च सर्वोऽप्यर्थः भागवते लभ्यते। गुणपूर्णत्वं भागवते प्रतिपादितं, तेनाहं गुणपात्रेण श्रीनिवासेन साम्प्रतं शोचामि रहितं लोकं पाप्मना कलिनेक्षितम् इति धराधर्मसंवादे। एते चान्ये च गुणाः यत्र विद्यन्ते तादृशः भगवान् श्रीकृष्णः स्वलोकं प्राप्तः, स्वलोकं गतः, अतः अहं शोचामि तेनाहं गुणपात्रेण श्रीनिवासेन साम्प्रतं लोकं दृष्ट्वा शोचामि इति गुणपूर्णत्वं पदे पदे प्रतिपादितमस्ति। भगवान् आनन्दमयः, ओम् आनन्दमयोऽभ्यासात् ओम् इति ब्रह्मसूत्रम्। आनन्दमयः इत्यस्य कोऽर्थः आनन्दमात्रः, आनन्दस्वरूपः, प्रचुरानन्दः इत्यर्थः, आनन्दपूर्णः इत्यर्थः, आनन्दविकारः इति न। ओं विकारशब्दान्येति चेन्न प्राचुर्यात् ओम् इति तत्रैव द्वितीयं सूत्रं तदधिकरणे। अस्य अर्थः भागवते लभ्यते, आनन्दमात्रम् अविकारमहं प्रपद्ये। आनन्दमयः इत्यस्य आनन्दमात्रः, आनन्दमात्रम् आनन्दविकारः इति नार्थः। अविकारमहं प्रपद्ये, तस्य विकारो नास्ति इत्येव अनन्तरपदे श्रूयते। एवमर्थोऽयं ब्रह्मसूत्राणां। निर्दोषत्वमपि अस्ति। यदा कृष्णस्य रासक्रीडा वर्णिता दशमस्कन्धे, परीक्षिन् महाराजः पृच्छति संस्थापनाय धर्मस्य, प्रशमाय इतरस्य च, धर्मसंस्थापनाय अवतीर्णः कृष्णः कथं रासलीलां कृतवान्, अयम् अधर्मः किल इति। तदा शुकमुनिः उत्तरं ददाति, तेजीयसां न दोषाय। बहुविचारः वर्तते तत्र। भगवतः श्रीकृष्णस्य अयं न दोषः भवति, बहुभुक्त्वं बालकानां दोषः न प्रौढानां। श्रीकृष्णः विषपानं कृतवान्, यं सर्वेऽपि कुर्वन्ति नैव। विषपानं यथा श्रीकृष्णस्य दोषः न जातः, तथा रासक्रीडा अपि कृष्णस्य न दोषाभवो भवति इति निर्दोषत्वं समर्थितमस्ति। मत्स्यावतारवर्णने अयं प्रसङ्गः भवति, मत्स्यः जातः केन कर्मणा, केन दुष्कर्मणा भगवान् मत्स्यो जातः इति प्रश्नः क्रियते। तत्र उच्यते, भगवान् मत्स्यसञ्जातः, परन्तु न यादृशस्तादृशः मत्स्यः, किन्तु अप्राकृतमत्स्यः, ज्ञानानन्दमयः मत्स्यः। तत्र जुगुप्सितत्वं किञ्चिदपि नास्ति इति उत्तरं दत्तमस्ति शुकमहर्षिणा। एवं निर्दोषत्वं समर्थितं। भगवानेव ज्ञेयः, स्वर्तव्यः, कीर्तितव्यश्च भगवान् इति परीक्षितराज प्रश्नोत्तरत्वेन शुकमुनिः वदति,
तस्मात् सर्वात्मना भगवानेव श्रोतव्यः कीर्तितव्यश्च मन्तव्यश्च इति वदति। तदनन्तरं भगवानेव गम्यः भगवानेव प्राप्यः भेजे खगेन्द्र ध्वजपादमूलम् इति तस्यैव गम्यत्वं प्राप्यत्वञ्च उक्तम्। एवञ्च अध्यायचतुष्टयस्य अर्थः यः विद्यते गुणपूर्णत्वं दोषदूरत्वं ज्ञेयत्वं गम्यत्वञ्च तत्र तत्र भागवते स्फुटतया प्रतिपादितमस्ति। भारतार्थविनिर्णयः इदमपि माहात्म्यं भागवतस्य। यदा भारतार्थे सन्देहो जायते तदा भागवतेन निर्णयः कर्तुं शक्यते। भारतान्तर्गतगीतायां कश्चन श्लोकः वर्तते, यदा अर्जुनः अहं नयोच्छे इति तूष्णीम् उपविशति, बन्धून् दृष्ट्वा व्यामोहेन बन्धुव्यामोहेन कलुषितमनस्कः अहं नयोच्छे इति गोविन्द गोविन्द अहं नयोच्छे इत्युक्त्वा तूष्णीम् उपविवेश। तदा बहु व्याजहार। तत्र उच्यते, कृष्णः वदति अशोच्यान् अन्वशोचस्त्वं प्रज्ञा वादांश्च भाषसे। अर्जुन त्वं यान् प्रति अन्वशोचः ते अशोच्याः, ते नित्या एव। प्रज्ञा वादांश्च भाषसे, बन्धून् हत्वा नरकं प्राप्स्ये इत्यादिकं वदसि किल, प्रज्ञावादांश्च भाषसे इति वर्तते। यदि अर्जुनस्य वादाः प्रज्ञावादाः प्रज्ञापूर्वकवादाः तदा कृष्णस्य उपदेशस्य कृष्णोपदेशस्य कः अवसरः? प्रज्ञावादान् स्वयमेव भाषते किल अर्जुन, तत्र संशयः जायते। प्रज्ञावादांश्च भाषसे इत्यस्य कोऽर्थः इति भारतान्तर्गतगीतायां विद्यमाने श्लोके इयं संशीतिः, प्रज्ञावादांश्च भाषसे इति प्रशस्य प्रशंसां कृत्वा पुनः स्वयम् उपदिशति। कः उपदेशस्य अवसरः यदा स्वयमेव अर्जुनः प्रज्ञावादान् भाषते? न, प्रज्ञावादान् इत्यस्य अयमर्थः, तत्र स्व इति आदौ पूरयित्वा केवलं स्वप्रज्ञावादान् भाषसे। अर्जुन त्वं स्वप्रज्ञावादान् भाषसे, स्वमनीषोत्थवचनानि भाषसे, न तु प्राज्ञसम्मतवचनानि, केवलं स्वप्रज्ञावचनानि भाषसे इत्येव अर्थः करणीयः। कुतः? भागवते विद्यते उमतिमहरदात्मविद्यया यः चरणरतिः परमस्य तस्य मेस्तु। भीष्मः शरतल्पे शयानः कृष्णम् एवं स्तौति। स्वसान्त्वनार्थम् आगतं कृष्णम् अवलोक्य भीष्मः स्तौति। कुमतिमहरदात्मविद्योपदेशं कृत्वा अर्जुनस्य कुमतिं यः आहरत् तस्य चरणरजः परमस्य तस्य मेस्तु, तस्य स्मृतिः मम अस्तु इति भीष्मः स्तौति। कुमतिमहरत् इति वर्तते। भारते तु गीतायां तु प्रज्ञावादान् भाषसे इति वर्तते। परस्परं विरोधो जायते। अर्जुनस्य वादाः प्रज्ञावादाश्चेत् कुमतिमहरत् कृष्णः कुमतिमहरत् इत्येतद् विरुद्धं जायते। अतः भागवतानुसारेण स्वप्रज्ञोत्थवचनानि केवलं स्वप्रज्ञोत्थवचनानि भाषसे इत्यर्थः करणीयः। एवं भारतार्थस्य विनिर्णयः यस्मात् सः ग्रन्थः भारतार्थविनिर्णयः। गायत्रीभाष्यरूपोऽसौ नारायणवर्म इति कश्चन किञ्चन स्तोत्रमस्ति भागवते। नारायणवर्मपारायणेन सर्वविधभयपरिहारः भवति, करोना भयपरिहारोऽपि भवति। नारायणमयं वर्म सन्नह्येद्भय आगते, भये आगते सति नारायणमयं वर्म सन्नह्येत्। नारायणवर्म सन्नद्धो